स्कन्दः अथ तृतीयोऽध्यायः। राजोवाच विष्णोरीशस्य मायिनामपि मोहिनी मायां वेदितुमिच्छामो भगवन्तः ब्रुवन्तु नः। नृत्येषु संयुष्मते वचो हरिकथामृतम् संसारतापनिस्तप्तो मर्त्यस्तत्तापभेषजम् अंतरिक्ष उवाच भूतानि भूतात्मा महाभूतैर्महाभुजः भुज ये भूतानि भूतात्मा महाभूतैर्महाभुजः ये भूतानि भूतात्मा महाभूतैर्महाभुजः तावचन्याद्यस्वमात्रात् प्रसिद्धये अंतरिक्षोवाच एतद्भूतानि भूतात्मा महाभूतैर्महाभुजः ससर्यो एवं दृष्टानि भूतानि प्रविष्टः पञ्चधातुभिः एकदशदात्मानं विभजन्ते गुणान् एवं सृष्टानि भूतानि प्रविष्टः पञ्चधातुभिः एकदा दशदात्मानं विभजन्ति शते गुणान् प्रचोदितैः प्रभुः इदं सृष्टम् आत्मानमिह सज्जते कर्माणि कर्मभिः कुर्वन् स निमित्तानि देहभृत् कर्मफलं गृह्णन् रमतीह सुखेतरम् कर्माणि कर्मभिः कुर्वन् सनिमित्तानि देहभृते तत्तत्कर्मफलं गृह्णन् सुखेतरम् कर्मगतिर्गच्छन् बह्वभद्रवः पुमान् कर्मगतिर्गच्छन्
भूतः सम्प्लवात् सर्गप्रलयावष्टुते वशः पप्लव आतन्ने व्यक्तं दैव गुणात्मकम् अनादिनिधनकालः ह्यव्यक्तायापकर्षति अनादिनिधनकालो हि अव्यक्तायापकर्षति शतवर्षा हि अनावृष्टिः भविष्यत्युल्बणा भुवि तत्कालोपचितोष्णार्को लोकान्त्रीन् प्रतपिष्यति पातालतलमारभ्य सङ्कर्षणमुखानलः शिखोनिष्ठगर्वर्धते वायुनेरितः वर्तको मेघगणो वर्षति स्पशतं तमाः हस्तिहस्ताभिर्लीयते सलिले विराट विराजमुत्सृज्य वैराजः पुरुषो नृप विशते सूक्ष्मं निविन्धनैवानलः वायुना हृतगन्धा भूस्थलिलत्वाय कल्पते तद्वितरसं ज्योतिष्वायोपकल्पते वायु ज्योतिः प्रलीयते
स्पर्शोऽवकाशेन वायुर्नभसि लीयते स्पर्शोऽवकाशेन वायुर्नभसि लीयते स्पर्शोऽवकाशेन वायुर्नभसि लीयते रूपं तु तमसा वायुर्गोरिप्रलीयते स्पर्शोऽवकाशेन वायुर्नभसि लीयते कालात्मनाहृतगुणं नभ आत्मनि लीयते कालात्मनाहृतगुणं नभ आत्मनि लीयते कालात्मनाहृतगुणं नभ आत्मनि लीयते मनो बुद्धिः सह वैकारिकै नृप इंद्रियाणि मनोबुद्धि सदवैकारिकै नृप इंद्रियाणि मनोबुद्धि सदवैकारिकै नृप अहङ्कारं स्वगुणैरहमात्मनि प्रविशन्यहङ्कारं स्वगुणैरहमात्मनि प्रविशन्यहङ्कारं स्वगुणैरहमात्मनि कालात्मनाहृतगुणं नभ आत्मनि लीयते इंद्रियाणि मनोबुद्धि सदवैकारिकै नृप प्रविशन्यहङ्कारं स्वगुणैरहमात्मनि माया भगवतः सर्गस्थित्यन्तकारिणी एषा माया भगवतः सर्गस्थित्यन्तकारिणी एषा माया भगवतः सर्गस्थित्यन्तकारिणी वर्णितास्माभिः किं भूय श्रोतुमिच्छसि त्रिवर्णावर्णितास्माभिः किं भूय श्रोतुमिच्छसि त्रिवर्णावर्णितास्माभिः किं भूय श्रोतुमिच्छसि एषा माया भगवतः सर्गस्थित्यन्तकारिणी त्रिवर्णावर्णितास्माभिः किं भूय श्रोतुमिच्छसि राजोवाच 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 सर्वैकामैश्वरी मायां दुस्तरामकृतात्मभिः यदैकामैश्वरीं मायां दुस्तरामकृतात्मभिः यदैकामैश्वरीं मायां दुस्तरामकृतात्मभिः तरन्पुञ्ज स्थूलधियो महर्षैदमच्युताम् तरन्त्यञ्च स्थूलधियो महर्षैदमच्युताम् तरन्त्यञ्च स्थूलधियो महर्षैदमच्युताम् राजोवाच यदैकामैश्वरीं मायां दुस्तरामकृतात्मभिः तरन्त्यञ्च स्थूलधियो महर्षैदमच्युताम् उवाच प्रबुद्ध उवाच कर्मण्यारभमानानां दुःखहत्ये सुखाय च कर्माण्यारभमानानां दुःखहत्ये सुखाय च कर्माण्यारभमानानां दुःखहत्ये सुखाय च विपर्यासं मिथुनीचारिणां नृणाम् पश्येत्तापविपर्यासं मिथुनीचारिणां नृपाम् पश्येत्तापविपर्यासं मिथुनीचारिणां नृपाम् प्रबुद्ध उवाच कर्माण्यारभमानानां दुःखहत्ये सुखाय च पश्येत्तापविपर्यासं मिथुनीचारिणां नृपाम् नित्यार्थेन वित्तेन दुर्लभेन आत्ममृत्युना नित्यार्थितेन वित्तेन दुर्लभेन नित्यार्थितेन वित्तेन दुर्लभेन पश्याप्तपशुभिः का प्रीतिः साधितैश्चनैः नित्यार्थितेन वित्तेन दुर्लभेन एवं लोकं परं विद्यानश्वरं कर्म निर्मितम् एवं लोकं परं विद्यानश्वरं कर्म निर्मितम् यध्वंसं यथा मण्डलवर्तिनाम् एवं लोकं परं विद्यानश्वरं कर्म निर्मितम्
तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् प्राप्ये परे च निष्णातं ब्रह्मण्युपशमाश्रयम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् भागवता धर्मा शिक्षेत् गुरुवात्मदैवतः ममानुवृत्त्यायैः तुष्येदात्मा आत्मदो हरिः सर्वतो मनसो संगमादौ संगं च साधुषु प्रश्रयं च भूतेष्वद्धा यथोचितम् तपस्तितीक्षां च मौनं स्वाध्यायमार्जवम् ब्रह्मचर्यमहिंसां च समत्वं द्वन्द्वसंख्ययोः शौचं तपस्तितीक्षां च मौनं स्वाध्यायमार्जवम् ब्रह्मचर्यमहिंसां च समत्वं द्वन्द्वसंख्ययोः सर्वत्र आत्मेश्वरान्वीक्षां कैवल्यमनिकेतता सर्वज्ञानेश्वरान्वीक्षां कैवल्यमनिकेतता सर्वज्ञानेश्वरान्वीक्षां कैवल्यमनिकेतता वसनं सन्तोषं येन केनचित् सन्तोषं येन केनचित् सन्तोषं येन केनचित् सर्वत्रात्मेश्वरान्वीक्षां कैवल्यमनिकेतता विविक्तवीरवसनं सन्तोषं येन केनचित् भागवते शास्त्रे निन्दामन्यत्र चापि भागवते शास्त्रे निन्दामन्यत्र चापि भागवते शास्त्रे निन्दामन्यत्र चापि मनोवाकर्मदण्डं च सत्यं शमदमावपि कर्मदण्डं च सत्यं शमदमावपि मनोवाकर्मदण्डं च सत्यं शमदमावपि सिद्धां भगवते शास्त्रे निन्दामन्यत्र चापि मनोवाकर्मदण्डं च सत्यं शमदमावपि श्रवणं कीर्तनं ध्यानं हरेः अद्भुतकर्मणः श्रवणं कीर्तनं ध्यानं हरेः अद्भुतकर्मणः श्रवणं कीर्तनं ध्यानं हरेः अद्भुतकर्मणः गुणानां च तदर्थेऽखिलचेष्टितम् जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम् जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम् श्रवणं कीर्तनं ध्यानं हरेः अद्भुतकर्मणः जन्मकर्मगुणानां च तदर्थेऽखिलचेष्टितम् दत्तं तपोदत्तं वृत्तं यच्चात्मनः प्रियम् इष्टं दत्तं तपो दत्तं वृत्तं यच्चात्मनः प्रियम्
वित्तं दत्तं तवो दत्तं नृत्तं यच्चात्मनः प्रियम् प्राणान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम् प्राणान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम् प्राणान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम् वित्तं दत्तं तवो दत्तं नृत्तं यच्चात्मनः प्रियम् प्राणान् सुतान् गृहान् प्राणान् यत्परस्मै निवेदनम् एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदम् एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदम् एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदम् परिचर्यां च उभयत्र महत्सुषु साधुषु परिचर्यां चोभयत्र भगवत्सु विदसादुषु परिचर्यां चोभयत्र भगवत्सु विदसादुषु एवं कृष्णात्मनाथेषु मनुष्येषु च सौहृदम् परिचर्यां चोभयत्र भगवत्सु विदसादुषु परस्परानुकथनं पावनं भगवद्यशः परस्परानुकथनं पावनं भगवद्यशः परस्परानुकथनं पावनं भगवद्यशः नितस्तुष्टिः निवृत्तिर्मित आत्मनः निवृत्तिर्मित आत्मनः निवृत्तिर्मित आत्मनः परस्परानुकथनं पावनं भगवद्यशः स्मारयन्तश्च मितो घौगहरं हरिम् भक्त्या सञ्जातया भक्त्या बिभ्रत्युत्पुलकां तनुम् भक्त्या सञ्जातया भक्त्या भक्त्या सञ्जातया भक्त्या वरस्तस्मारयन्तश्च नितो कौतहरं हरिम् भक्त्या सञ्जातया भक्त्या विप्रत्युत्पुलकां तनुम् क्वचित् रुदति अच्युत चिन्तया क्वचित् हसन्ति नन्दन्ति वदन्त्यलौकिकाः क्वचित् रुदत् नन्दन्ति वदन्ति अलौकिकाः चिन्तया दशन्ति नन्दन्ति वदन्त्यलौकिकाः क्वचित् हसन्ति नन्दन्ति लौकिकाः नृत्यन्ति गायन्ति अनुशीलयन्त्यजम् भवन्ति तूष्णी परमेत्य निर्वृता नृत्यन्ति गायन्ति अनुशीलयन्त्यजम् भवन्ति तूष्णी परमेत्य निर्वृता नृत्यन्ति गायन्ति अनुशीलयन्त्यजम् भवन्ति तूष्णी परमेत्य निर्वृताः क्वचित् नृत्यन्ति दक्षिणया क्वचित् नन्दन्ति वन्दन्त्यलौकिकाः नृत्यन्ति गायन्ति अनुशीलयन्त्यजम् भवन्ति तूष्णी परमेत्य निर्वृताः इति भागवतं धर्मान् शिक्षन् भक्त्या तदुत्थया धर्मान् शिक्षन् भक्त्या तदुत्थया नारायणपदो मायामञ्जस्तरति दुस्तरा नारायणपदो मायामञ्जस्तरति दुस्तराम् नारायणपदो मायामञ्जस्तरति दुस्तराम् इति भागवतां धर्मान् शिक्षन् भक्त्या तदुत्थया नारायणपदो मायामञ्जस्तरति दुस्तराम् नारायणाभिधानस्य ब्रह्मणः परमात्मनः नारायणाभिधानस्य ब्रह्मणः परमात्मनः ब्रह्मणो वक्तुं यूयं हि ब्रह्मवित्तमाः ब्रह्मवित्तमाः
परमात्मनः निष्ठानप्रथमो वक्तुं योग्यं विप्पलायन उवाच विप्पलायन उवाच हेतुरहेतुरस्य सुषिप्तिषु यद्बहिश्च देहेन्द्रियं हृदयानि चरन्ति येन जीवितानि ददवेहि परं नरेन्द्र संजीवितानि ददवेहि परं नरेन्द्र संजीवितानि ददवेहि परं नरेन्द्र विप्पलायन उवाच सुचित्तमपरयेतरहेतरस्य यत्सत्त्वजातसुषुप्तिषु सत्त्वदृष्ट्या देहेन्द्रियासु हृदयानि चरन्ति येन संजीवितानि ददवेहि परं नरेन्द्र विशति वागुत चक्षुरात्मा ज्ञानेन्द्रियान्ययतानलमर्चिषस्व बोधक निषेधत आत्ममूलम् अर्थोक्तमागयदृते न निषेध सिद्धिः रजस्तमयिति त्रिविदेकमादौ सत्त्वं रजस्तमयि त्रिविदेकमादौ सत्त्वं रजस्तमयि त्रिविदेकमादौ महानहमिति प्रवदन्ति जीवम् सूत्रं महानहमिति प्रवदन्ति जीवम् सूत्रं महानहमिति प्रवदन्ति जीवम् ज्ञानक्रियार्थफलरूपतयोर्शक्तिः ब्रह्मैव भाति सदसच्चतयोः परं यत् सत्त्वं रजस्तमयि त्रिविदेकमादौ सत्त्वं महानहमिति प्रवदन्ति जीवम् ब्रह्मैव भाति सदसच्चतयोः परं यत् आत्माजनमरिष्यति नैधतेऽसौ पूयते सवन विद्यभिचारिणां हि षट्पदनपाप्युपलब्धिमात्रम् यतेन्द्रियबलेन विकल्पितं सत् तरुष्व विनिश्चितेषु
जीवमुपधावति तत्र तत्र गणेन्द्रमिहीच्च स प्रसुप्ते आशयमृते तदनुस्मृतिर्नः अभ्यनावतरणीशनयोरुभक्त्या हेतो बलान्विधमेद्गुणकर्म जानी उपलभ्यत आत्मतत्त्वम् साक्षात् यथामलदृशो सवितुः प्रकाशः कर्मयोगं वदत नः पुरुषो येन संस्कृतः विधेयेनाशु कर्माणि नैष्कर्म्यं विन्दते परम् राजोवाच कर्मयोगं वदनः पुरुषो येन संस्कृतः विधीयेनाशु कर्माणि नैष्कर्म्यं विन्दते परम् एवं पृष्ठवृत्तिं पूर्वं पृच्छं पितुरन्तिके ब्रुवन् ब्रह्मणः पुत्राः तत्र कारणमुच्यत कर्म विकर्मेति वेद वेदो न लौकिकः तत्र मुह्यन्ति सूरयः परोक्षवादो वेदोऽयं बालानामनुशासनम् कर्ममोक्षाय कर्माणि विदत्ते यगदं यथा परोक्षवादो वेदोऽयं कर्ममोक्षाय कर्माणि विदत्ते यगदं यथा नाचरेयस्तु वेदोक्तं स्वयज्ञं
स्वयं अग्न्योजितेन्द्रियः नाचरेत्यस्तु वेदोक्तं स्वयमज्ञोजितेन्द्रियः नाचरेत्यस्तु वेदोक्तं स्वयमज्ञोजितेन्द्रियः विकर्मणा हि अधर्मेण मृत्योर्मृत्युमुपैति सः विकर्मणाख्यधर्मेण मृत्योर्मृत्युमुपैति सः विकर्मणाख्यधर्मेण मृत्योर्मृत्युमुपैति सः नाचरेत्यस्तु वेदोक्तं स्वयमज्ञोजितेन्द्रियः विकर्मणाख्यधर्मेण मृत्योर्मृत्युमुपैति सः वेदोक्तमेव कुर्वाणो निस्सङ्गो अर्पितम् ईश्वरे वेदोक्तमेव कुर्वाणो निस्सङ्गो वेदोक्तमेव कुर्वाणो निस्सङ्गो अर्पितमीश्वरे लभते सिद्धिं रोचनार्था फलश्रुतिः निष्कर्म्या लभते सिद्धिं रोचनार्था फलश्रुतिः निष्कर्म्या लभते सिद्धिं रोचनार्था फलश्रुतिः वेदोक्तमेव कुर्वाणो निस्सङ्गो अर्पितमीश्वरे निष्कर्म्या लभते सिद्धिं रोचनार्था फलश्रुतिः आतु हृदय ग्रन्थिं निर्जिहीषुः परात्मनः देवं तत्रोक्तेन च केशवम् अनुग्रह आचार्या तेन सन्दर्शितागमः महापुरुषमभ्यर्थेन्मूर्त्या विमतयात्मनः लब्धानुग्रहाचार्यात्वेन सन्दर्शिताः मुखमासीनः प्राणसंयमनादिभिः सन्न्यासकृतरक्षोर्चयेदरिम् चादौ हृदये चापि यथा लब्धोपचारकैः द्रव्यचित्यात्मलिङ्गानि निष्पाद्य प्रोक्ष्य चासनम् आद्यादीनुपकल्प्यात् सन्निधाप्य समाहितः प्रसन्न्यासो मूलमन्त्रेण च अर्चयेत् पार्षदां तां तामूर्तिं स्वमन्त्रतः
बाल्याध्याटमनीयाद्यैः स्थानवासो विभूषणैः चन्द्रमाद्यांशतस्रग्भिः धूपदीपोपहारकैः साङ्गं सम्पूज्य विधिवते स्तवैः स्तुत्वा नमेधरिम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजये धरेः आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजये धरेः आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजये धरेः तेजामाधाय शिरसि स्वधामुद्वास्य सत्कृतम् आत्मानं तन्मयं ध्यायन् मूर्तिं सम्पूजये धरेः एवमग्नि अर्कतो यादो अतिथौ हृदये च यः तदीश्वरमात्मानम् अचिरात् उच्यते हि सः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे तृतीयोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे तृतीयोऽध्यायः। श्रीमद्भागवते